ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं सर्वादौ दिव उत् इति सूत्रगतं विचारं पठितवन्तः। दिवः अन्तादेशः उकारः स्यात् पदान्ते इति तस्य अर्थः अस्माभिः दृष्टः। तत्र सुद्युभ्यां सुद्युभिः इत्यादीनि रूपाणि साधितानि। उतः तप्रकरणं तु भाव्यमानः उकारः सवर्णग्राहकः भवति इति ज्ञापनार्थं भवति इति व्याख्यायाः वचनम् अस्माभिः दृष्टं। तदनन्तरं तत्र रेफान्ताः शब्दाः पठितुम् आरब्धाः। चतुर् इति शब्दः तत्र स्वीकृतः। चत् इति धातोः औणादिकः उरन् इति प्रत्ययः भवति। तस्मिन् प्रत्यये कृते चतुर् इति शब्दः तत्र सिद्धः भवति। ततः चत्वारः चतुरः चतुर्भिः नाम तदेव चतुरुण्डुहोरामुदात्तः इति सूत्रं यत् पठितं तस्य प्रयोगः अत्र अस्माभिः दृष्टः। चतुर्भ्यः चतुर्भ्यः इत्यादीनि रूपाणि तत्र साधितानि। तत्र नुडागमविधायकं सूत्रम् एकं विशेषेण अस्माभिः पठितं षट्चतुर्भ्यश्च इति। तत्र दृष्टं यत् षट्संज्ञकेभ्यः चतुरश्च परस्य नुडागमः स्यात् इति। ततः अणत्वं विहितं तत्र अणकारस्य द्वित्वपक्षे अपि रूपं भवति इत्यपि दृष्टं चतुर्णाम् इति रूपं साधितं। ततः रोहसुपि इति सूत्रम् अस्माभिः पठितं। सप्तमी बहुवचने रोरेव विसर्जनीयः नान्यरेफस्य इति तस्य अर्थः दृष्टः। तदनन्तरं षत्वं षत्वस्य च तत्र द्वित्वे प्राप्ते शरोचि इति सूत्रम् अस्माभिः पठ्यमानं वर्तते। शरोचि इति सूत्रस्य तत्र अर्थः दृष्टः अचिपरे शरः द्वे नस्तः इति। परन्तु तत्सूत्रसम्बद्धः कश्चन विचारः व्याख्यायां यः कृतः सः तु द्रष्टव्यः वर्तते इति। एतावान् भागः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्य नवमः पाठः सम्पन्नः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य दशमः पाठः अस्माकं क्रमे आरब्धो भवति। अस्मिन् दशमे पाठे तत्र तदेव शरोचि इति सूत्रगतः विचारः यः आरब्धः वर्तते तद्विषये अस्माभिः अग्रे कथनीयं पठनीयं वर्तते। नाम चतुर्षु इत्यत्र तत्र अचिपरे शरो द्वे नस्तः इति। नाम अचोरहाभ्यां द्वे अचः पराभ्यां रेपः काराभ्यां परस्य यरो द्वे वा स्तः इति तस्य अर्थः अस्माभिः दृश्यते। अतः तस्य द्वित्वं यदि अत्र स्यात् नाम तेन सूत्रेण यदि अत्र द्वित्वं स्यात् तर्हि चतुर्षु इत्यत्र विद्यमानः यः षकारः इत्यस्य द्वित्वे सति चतुर्षु इति अनिष्टं रूपं भविष्यति। तत्तु इदं रूपम् अस्माकं नापेक्षितं। तदर्थमेव तत्र उक्तम् अचिपरे शरः न द्वे स्तः। नाम अचः परतः यः शर् भवति तस्य द्वे न भवतः नाम द्वित्वं न भवति इति। एवं खलु। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत् तदेव शरोचि अचोरहाभ्याम् इत्यतः द्वे इति नादिन्याक्रोशे पुत्रस्य इत्यतः नेति
चानुवर्तते तदाह अचिपर इत्यादिना कथयति। तथा च चतुर्षु इत्येकषकारमेव रूपम् इति। एवं खलु चतुर्षु अचः परे अचिपरे नाम अच् यदा परतः भवति भवन्तः द्रष्टुं शक्नुवन्ति अस्मात् ष इति वर्णात् परतः अच् इति वर्णः वर्तते। नाम अस्मादपि अग्रे यः वर्णः वर्तते सः वर्णः अच् इति वर्णः वर्तते। अतः तस्य अच् इत्यस्य स्थाने अयं तत्र आदेशः न भवति नाम द्वित्वादेशः न भवति नाम षकारः द्वित्वं नैव प्राप्नोति इति। ततः तत्र अत्रैव व्याख्याता कथयति अग्रे लोपस्य वैकल्पिकत्वात् इति भावः। नैव ततः पूर्वं किमपि उक्तं खलु तथा च चतुर्षु इति एकषकारमेव रूपं तदनन्तरं न च सत्यपि द्वित्वे नाम द्वित्वं भवतु कः क्लेशः तत्र द्वयोः षकारयोः निवारणं मुख्यम् इत्येव किल विषयः। अतः द्वित्वं कुर्मः द्वित्वानन्तरं प्रकारान्तरेण अस्य लब्धस्य अतिरिक्तस्य षकारस्य वयं निवृत्तिं कर्तुं शक्ष्यामः। एवं खलु तदेव कथयन् अस्ति न च सत्यपि द्वित्वे झरोझरि सवर्णे इति लोपादेव एकषकाररूपसिद्धेः इदं व्यर्थम् इति वाच्यं। नाम झरोझरि सवर्णे इत्यनेन एकः षकारः यः वर्तते नाम एकस्य षकारस्य लोपः भविष्यति एकः षकारः अथवा एकषकारयुक्तं रूपम् अस्माकं सविधे उपलब्धं भविष्यति। अतः इदं व्यर्थम् इति न वाच्यम् इति तु न वक्तव्यम्। कुतः कथयति लोपस्य वैकल्पिकत्वादिति भावः नाम लोपः यः वर्तते सः विकल्पेन प्रवर्तते कः अचोरहाभ्यां द्वे। अतः द्वित्वपक्षे तु भवान् तत्र एकस्य षकारस्य लोपं करिष्यति एवं खलु झरोझरि सवर्णे इत्यनेनापि विकल्पेन खलु लोपः क्रियते। द्वित्वं तु अस्ति एव विकल्पेन परन्तु झरोझरि सवर्णे इति लोपोऽपि वैकल्पिकः एव वा न वा। अतः लोपस्य वैकल्पिकत्वात् इति भावः। तर्हि एकस्मिन् पक्षे एव लोपः भविष्यति अपरस्मिन् पक्षे तु अस्य षकारस्य श्रवणं भविष्यत्येव खलु वा न वा। तर्हि यस्मिन् पक्षे अस्य षकारस्य श्रवणं भविष्यति तस्मिन् पक्षे षकारद्वयं द्रक्ष्यते एव। अतः इदं सूत्रं नितान्तम् अपेक्षितं। शरोचि इत्यनेन नित्यतया तत्र लोपः नाम निषेधः एव वक्तव्यः। नाम यदि अचः पराभ्यां रेपहकाराभ्यां परतः यः शर् तस्य शरः लोपः तस्मादपि शरः परतः यदि अच् प्रत्याहारस्थः कश्चन वर्णः वर्तते अर्थात् कश्चन स्वरः वर्तते तर्हि तद्वित्वं न भवति। एवं किल प्रकृते उकारः वर्तते किल तर्हि प्रकृते द्वित्वं न भवति परन्तु शर् प्रत्याहारस्थः वर्णः अपि सः अपेक्षितः। एवं खलु भवन्तः एवं शङ्कां न कर्तुं शक्नुवन्ति यत् न ह्यस्ति हर्यनुभवः एवं खलु तत्र तु यकारः वर्तते तस्य द्वित्वस्य विषयः। ततः च परतः अच् यद्यपि अस्ति परन्तु सः यकारः शरप्रत्याहारेण अन्तर्भवति इति तत्र विकल्पद्वित्वार्थं नास्ति दोषः इति तत्र अस्माभिः अवधानं कर्तव्यम्। सम्यक् इति कश्चन विशेषः। अधुना चतुर् इति शब्दस्य समासे
कश्चन विशेषः अग्रे अस्ति उच्यमानः। किं कथयन्नस्ति इति पश्यामः। कथयति, प्रियाः चत्वारः यस्य, नाम यस्य चत्वारः प्रियाः भवन्ति इति बहुव्रीहौ प्रियचतुरशब्दः विशेष्य निघ्नः एकद्विबहुवचनान्तः इति। प्रियचतुर् इति यः शब्दः वर्तते विशेष्य निघ्नः, सः एकद्विबहुवचनान्तः भवितुमर्हति, तत्र क्लेशो नास्ति। यतोहि अत्र बहुव्रीहिः वर्तते, अन्यपदार्थप्रधानत्वम् अत्र लभ्यते। अन्यपदार्थः कश्चन एकोऽपि भवितुमर्हति, अन्यपदार्थत्वेन कौचन द्वौ अपि भवितुमर्हतः, अन्यपदार्थत्वेन केचन बहवः अपि तत्र भवितुम् अर्हन्ति। तत्र क्लेशः नास्ति। अतः तत्र उच्यते प्रियचतुर्शब्दः विशेष्य निघ्नः एकद्विबहुवचनान्तः वर्तते। कथयति, तस्य सौ रूपमाह इति, नाम सुप्रत्यये परतः तस्य किं रूपं भवति इति कथयति इति। किं कथयति, प्रियचत्वारिति। अतः अर्थात् प्रियचत्वाः इति मूले यद् रूपं दत्तम् अस्ति तत्। वस्तुतः व्याख्यातुः प्रियचत्वारिति इति तु चिन्तनीयं। तत्र प्रियचत्वाः इति सिद्ध्यति खलु, अतः तत्र इति यदि परतः वर्तते तर्हि शाकल्यलोपः भवेत्। अतः प्रियचत्वा इति वक्तव्यम्। अथवा विसर्गात् अपि प्राक्तनस्थितिः या भवति तेन सह इति शब्दं योजयित्वा कथयन्नस्ति एषः इति अहं चिन्तयामि। नाम प्रियचत्वा इति वक्तव्यमिति मम अभिप्रायः। परन्तु सङ्गतिः कर्तुं शक्यते, विसर्गादपि पूर्वं या स्थितिः वर्तते रेफरूपा, तेन सह इति मेलयित्वा कथयन्नस्ति। मूले उक्तं प्रियचतुर् इति शब्दस्य प्रथमाविभक्तेः एकवचनस्य रूपं कथयितुम् अथवा तत्र इङ्गितं कर्तुं। सम्यक् कथयति, प्रियचतुर् इति स्थिते चतुर्णोः रामुदात्तः इति इत्युकारात् आम्। चतुर्णोः रामदात्तः इत्यनेन सूत्रेण प्रकृते प्रियचतुर् इत्यत्र तकारात् परतः यः उकारः वर्तते तस्मात् परतः आम् इति भवति। एवं खलु, प्रियचतु आ ऋस्, प्रियचत्वा तु आ अनयोः यण् भवति, प्रियचत्वार्स्। कथयति, इति स्थिते आम्, नाम यणः अनन्तरं प्रियचत्वार्स् इति स्थितिः खलु लब्धा। अग्रे कथयति, तस्य आङ्गत्वेन तदन्तेऽपि प्रवृत्तेः इति। नाम तस्य आङ्गत्वं, नाम अङ्गाधिकारे तत् पठ्यते। अतः किं पठ्यते अङ्गाधिकारे? आम् विधायकम्, आमागमविधायकं सूत्रं, तत् किं, चतुर्णोः रामुदात्तः। अतः तस्य आङ्गत्वेन तदन्तेऽपि प्रवृत्तेः, नाम आङ्गत्वेन तदन्तेऽपि तत् प्रवर्तते इति भावः। अतः चतुर्शब्दस्य तु भवत्येव, चतुरन्तस्यापि सः आम् इति आगमः भवत्येव इति कथयति। ततः उकारस्य यण्, नाम उकारः यः वर्तते तस्य यण् भवति। एवं खलु। कथयति, हल्ङ्यादिलोपश्चेति भावः। प्रियचत्वार्स्, हल्ङ्यादिलोपः इत्यनेन सकारस्य लोपः क्रियते। रेफः यः वर्तते तस्य विसर्गः भवति, प्रियचत्वाः इति रूपं प्रथमाविभक्तेः एकवचने सिद्ध्यति। एवं खलु। ततः तत्र अग्रे सम्बोधनस्य रूपं ददाति, कथयति, हे प्रियचत्वः। व्याख्याता तत्र कथयति हे प्रियचत्वरिति। अत्रापि वस्तुतः हे प्रियचत्व इति वक्तव्यं। तथापि विसर्गात् प्राक्तनस्थितिम् आश्रित्य, रेफरूपां स्थितिम् आश्रित्य रेफेण सह इति इत्यस्य मेलनं कृत्वा
तथा सः लिखितवान् अस्ति। यद्यपि तथा न युज्यते, सः तत्सन्धिकार्यं पदेषु न सम्भवति, तत्सन्धिकार्यम् अयुक्तम् इत्येव यद्यपि भवति। समीचीनं। कथयति अं सम्बुद्धौ इति अम् इति भावः, नाम अं सम्बुद्धौ इत्यनेन सूत्रेण सम्बुद्धेः प्रसङ्गे चतुर् इति शब्दस्य अम् इति आगमः भवति। अयं स एव आगमः यथा अस्माभिः यः आगमः अस्माभिः अनडुः इति शब्दविषये पठितः तत्र। समीचीनम्। अतः चतु र सु प्रियचत्वर् स। समीचीनं। हल्ङ्यादिना सोर्लोपः, रेफस्य विसर्गः, हे प्रियचत्वः इति रूपं तत्र भवति। तत्र द्विवचने, नाम प्रथमा द्विवचने बहुवचने च सम्बोधनद्विवचने बहुवचने च रूपम् अग्रे उच्यमानं वर्तते। प्रियचत्वारौ, प्रियचत्वारः कथयति व्याख्याता। प्रियचत्वाराविधि अग्रे कथयति सुटि सर्वनामत्वात् आम्। सुटि सर्वनामस्थानत्वात् आम्, नाम सुटः तत्र सुडनपुंसकस्य इति शास्त्रानुसारं सर्वनामस्थानत्वं भवति। अतः तत्र प्रियचत्वर् इत्यस्मात् परतः औ यदा प्रत्ययः भवति तदा सर्वनामस्थानसंज्ञकः सः औ परतः विद्यमानः सन् प्रकृते आमं प्रापयति। अतः प्रियचत्वार् औ प्रियचत्वारौ इति रूपं भवति। सम्यक्। ततः बहुवचने अस् प्रत्ययः भवति। प्रियचत्वार् अस्, अत्रापि आमागमः भवत्येव। प्रियचत्वारः इति रूपं भवति। एवं खलु। तर्हि प्रथमा सिद्धा, सम्बोधनप्रथमा अपि सिद्धा। सम्बोधने द्वितीया, सम्बोधने द्विवचने हे प्रियचत्वारौ, हे प्रियचत्वारः इत्येवं रूपाणि तत्र अवगन्तव्यानि। समीचीनं। ततः द्वितीया विभक्तेः एकवचने प्रियचत्वारम् इति रूपं भवति। द्विवचने प्रियचत्वारौ नास्ति, तत्र परिवर्तनं तद्वदेव भवति। शसादावां न, एवं खलु। नाम शस् प्रत्यये परतः तु आं न भविष्यति, यतः सर्वनामस्थानसंज्ञके परतः एव अयम् आं विहितः वर्तते इति कारणात्। समीचीनम्। अतः तत्र प्रियचतुर् शस्, प्रियचतुर् अस्, प्रियचतुरस् सस्य ऋत्वविसर्गे सति प्रियचतुरः इति द्वितीया विभक्तेः बहुवचने रूपं सिद्धं भवति। तृतीया विभक्तेः एकवचने टा प्रत्ययः तस्य आ इति अवशिष्यते। अतः प्रियचतुर् आ प्रियचतुरा इत्येव रूपं तत्र भवति। द्विवचने भ्यामि परतः प्रियचतुर्भ्यां, बहुवचने प्रियचतुर्भिः, चतुर्थी एकवचने प्रियचतुरे ङे प्रत्ययः भवति। तावदेव प्रत्ययः मेलनीयः, तावदेव अन्यत् किमपि नास्ति। प्रियचतुरे, प्रियचतुर्भ्यः भ्यसि सति प्रियचतुर्भ्यः। ततः नहीं, द्विवचने प्रियचतुर्भ्यां, तदनन्तरं प्रियचतुर्भ्यः। ततः पञ्चमी विभक्तेः एकवचने प्रियचतुरः, द्विवचने प्रियचतुर्भ्यां, बहुवचने प्रियचतुर्भ्यः। षष्ठी विभक्तेः एकवचनस्य रूपं दत्तं प्रियचतुरः, द्विवचनस्यापि रूपं व्याख्यात्रा प्रदत्तं प्रियचतुरोः। बहुवचने कथयति किम्? आमि, नाम आं परतः भवति। प्रियचतुर् आम् इत्यवस्थायाम् इति स्थितौ कथयति षट्चतुर्भ्यश्च इति नुटमाशङ्क्याः। नाम षट्चतुर्भ्यश्च इत्यनेन नुट् स्यात्, एवं खलु। परन्तु नुट् तु अत्र नापेक्षितः, अतः नुटमाशङ्क्याः गौणत्वे त्विति, एवं खलु। मूले पश्यन्तु, गौणत्वे तु नुट् नेष्यते, गौणत्वे सति नुट् न भवति, प्रधाने एव नुट् भवति इति कथयति। षट्चतुर्भ्यश्च इति बहुवचननिर्देशात्, नाम कथम् अयं सिद्धान्तः प्रतिपाद्यते यद् गौणत्वे नुट् नापेक्ष्यते इति, तदेव उच्यते। षट्चतुर्भ्यश्च इति बहुवचननिर्देशात् तदर्थप्राधान्ये एव नुट् इति भावः, अन्यथा एकवचनेन अपि भवितुमर्हति खलु।
अपि च षट् चतुर्भ्यः चतुर्भ्यः इति बहुवचनार्थः बहुवचने एव भवति। अतः अर्थः नाम अयमर्थः अत्र ज्ञातः भवति। यदा अयं चतुर्शब्दः नित्यबहुवचनान्तः उपयुज्यते तदा एव अस्य तत्र नुडागमः भवति। यदा गौणत्वात् नित्यबहुवचनान्तः एषः चतुर्शब्दः कस्यचित् शब्दस्य अन्ते तिष्ठन् उत्तरपदत्वेन गौणत्वेन प्रयुज्यमानः भवति तदा तु अत्र नुट् न भवति इति ज्ञापनाय एव चतुर्भ्यः इत्यत्र बहुवचनं प्रयुक्तं वर्तते। अन्यथा षट्चतुरोः इति वा वक्तुं शक्नोति स्म सूत्रकारः। सम्यक् कथयति तदर्थ बहुवचननिर्देशात् तदर्थप्राधान्ये एव नुडिति भावः। प्रकृते तु बहुव्रीहिः, अतः चतुर् इत्यस्य अर्थप्राधान्यं न भवति। सम्यक् अपि तु अन्यस्य पदार्थस्य एव प्राधान्यम् अत्र भवति इति भावः। अतः तत्र प्रियचतुराम् इत्येव रूपं भवति। सम्यक् ततः सप्तमी विभक्तेः एकवचनस्य रूपं कथयति प्रियचतुरि। प्रियचतुरि इत्यस्मात् ङिप्रत्यये परतः तत्र ईतस्य अवशिष्टः भवति प्रियचतुरि इति रूपं सिद्धं भवति। ततः अग्रे तत्र द्विवचने प्रियचतुरोः इति पूर्ववदेव भवति, बहुवचने सुप् प्रत्ययः आयाति। प्रियचतुर्षु यथा चतुर्षु इति साधितं तद्वदत्रापि षत्वे सति प्रियचतुर्षु इति रूपं भवति। व्याख्याता अग्रे कथयति प्रियचतुर्णामिति। मूले पश्यन्तु, प्राधान्ये तु स्यादेव इति। प्राधान्यं यदा विवक्षितं भवति तदा तु भवत्येव। यदा केवलः चतुर्शब्दः एव प्रयुज्यमानः भवति तदापि तस्य प्राधान्यम् अस्ति एव। कर्मधारयादावपि प्राधान्यं भवत्येव। यथा उदाह्रियते एव किं परमचतुर्णां परमाश्च इमे चत्वारश्च परमचत्वारः तेषां परमचतुर्णाम्। अतः अत्र प्राधान्यम् अस्ति एव इति कृत्वा अत्र तु नुट् भवत्येव। कथयति कर्मधारयः विग्रहः उक्तः एव। ततः अग्रे कथयति आङ्गत्वात् तदन्तादपि नुडिति भावः। नाम प्रकृते नुडिविधायकं शास्त्रं षड्चतुर्भ्यश्च इति अङ्गाधिकारे पठितं वर्तते इति कृत्वा पदाङ्गाधिकारे तस्य च तदन्तस्य च इति कृत्वा तदन्तादपि अयं नुट् भवत्येव इति भावः। एवञ्च परमचतुर्णाम् इति रूपम् इत्यत्र नुट् भवितुम् अर्हत्येव, क्लेशो नास्ति। समीचीनम्। अपि च अत्र गौणत्वं नास्ति, प्राधान्यमेव चतुर्शब्दस्य वर्तते। अतः परमचत्वारः परमचतुरः इत्यादीनि बहुवचनस्थान्येव रूपाणि, नाम बहुवचने एव अत्र रूपाणि भविष्यन्ति इत्यपि तत्र अस्माभिः भवति स्मर्तव्यम्। समीचीनम्। ततः इतिरान्ताः अर्थात् रेफान्ताः शब्दाः अधुना सम्पन्नाः। समीचीनम्। अधुना अग्रे अग्रिमवर्णः यः भवति लकारः, तदन्ताः शब्दाः कथयिष्यन्ते। अतः तत्र कथयति व्याख्याता अथ लकारान्ताः निरूप्यन्ते। कमलमिति मूले पश्यन्तु, कमलं कमलां वा आचक्षाणः इत्युक्तं खलु। कमल् इति भवति। नाम लकारान्तः शब्दः कथं सिद्ध्यति इत्येतस्मिन् विषये किञ्चिदत्र उच्यमानं वर्तते। तस्य व्युत्पत्तिः का कथम् इति कथयति। सर्वादौ कथयति कमलम् इत्यस्य अर्थं कथयति। कमलम् अर्थात् पद्मं, पुष्पविशेषः भवति, प्रसिद्धः भवति, वयं जानीमः। कथयति कमला लक्ष्मीः। नाम कमल इति अकारान्तः शब्दः यः नपुंसकलिङ्गे तमाश्रित्य, कमला इति आकारान्तः च यः वर्तते तमाश्रित्यापि वयं तत्र
कमल इति लकारान्तस्य शब्दस्य निर्माणं कर्तुं शक्नुमः। समीचीनं। कथयति कमला लक्ष्मीः कमलाम् आचष्टे इत्यर्थे, अथवा कमलम् आचष्टे इत्यपि भवितुमर्हति। कथयति कमला शब्दात् तत्करोति तदाचष्टे इति णिचि, एवं खलु। सनादिः एषः णिच्, तत्करोति तदाचष्टे इत्यस्मिन् अर्थे विधीयते। तत्करोति तदाचष्टे इति णिचि नाम णिचि परतः सनाद्यन्ताधातवः इति धातुत्वात्, सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा विधीयते। धातुत्वात् तदवयवस्य सुपः लुकि, तस्य अवयवभूतः यः सुप् तस्य लुकि सति, एवं खलु। कथं विग्रहः, कथं कमलाम् आचष्टे इति विग्रहः। कमला अम् इति एतस्मात् द्वितीयान्तात् तत्करोति तदाचष्टे इत्यनेन सूत्रेण तत्र णिच् प्रत्ययः भवति इत्यर्थः। णिच् एषः यः णिच् वर्तते सः सनादिः, नाम सनादिषु अन्तर्भवति। अतः ण्यन्तस्य अस्य सनाद्यन्ताधातवः इत्यनेन तस्य लोपः भवति। कमला अम् णिच्। एवमेव यथा अस्माभिः स्त्रीलिङ्गे कमला इति शब्दः स्वीकृतः वर्तते, एवमेव नपुंसकलिङ्गे विद्यमानः कमलशब्दः अपि स्वीकर्तुं शक्यते। कमल अम् णिच्। सम्यक्। कथयति णिचि सनाद्यन्ताधातवः इति धातुत्वात् तदवयवस्य सुपो लुकि, नाम विग्रहे यः अम् इति श्रूयमाणः वर्तते सः सुप्, तस्य सुपः लुक् भवति। केन? सुपो धातु प्रातिपदिकयोः इत्यनेन। का स्थितिः जायते? कमल णिच् अथवा कमला णिच्, नाम कमलशब्दपक्षे कमल णिच्, कमलाशब्दपक्षे कमला णिच्, णिचः इ अवशिष्यते। कमल इ कमला इ। सम्यक्। कथयति सुपो लुकि अणाविष्ठवत् प्रातिपदिकस्य इति इष्ठवत्वात् टिलोपे, नाम अणाविष्ठवत् प्रातिपदिकस्य, नाम णिच् अस्य अर्थः कः वर्तते? इदं वचनमपि अग्रे एव पठिष्यते अस्माभिः। नाम णि प्रत्यये परतः प्रातिपदिकस्य इष्ठपदभावः भवति। इष्ठपदभावः कुतः अपेक्षितः? यतोहि टेः इत्यस्य सूत्रस्य प्रवृत्तिः भवेत् टिलोपार्थम्, एवं खलु। अतः प्रकृते टेः इत्यनेन इष्टवद्भावे प्राप्ते सति तत्र कमला अथवा कमल इत्यनयोः टेः लोपः क्रियते। तदिदं सर्वम् अग्रे अस्माभिः विस्तरेण पठिष्यते। सद्यः लकारान्तः शब्दः कमल इति शब्दात् कमला इति शब्दात् च कथं सिद्धः भवति इत्येतस्मिन् अर्थे अत्र युक्तयः दर्श्यमानाः वर्तन्ते। किञ्च कमलाम् आचष्टे, आचष्टे अर्थात् आख्याति अथवा कथयति। आङ् उपसर्गपूर्वकम् अत्र चक्षिं व्यक्तायां वाचि इति धातोः रूपम् इदं भवति चष्टे इति। आचष्टे आख्याति, आवदति आकथयति इति वा। कथयति टिलोपे कमल् इति रूपं, नाम कमल् इति शब्दः सिद्धः भवति, मूलशब्दः सिद्धः भवति। समीचीनं। तस्य प्रथमाविभक्तेः एकवचने तत्र कमल् इत्येव रूपं भवति। एवं किल। ततः प्रकृते तद् कमल् इत्यस्मात् सुप्रत्ययः भवति, तस्य हलन्यादिना लोपः भवति। कमल् इति प्रथमाविभक्तेः एकवचने रूपं सिद्धं भवति। समीचीनं। द्विवचने कमलौ इति, नाम औ इति प्रत्ययः भवति, कमलौ इति सिद्ध्यति। तदेव व्याख्याता कथयति औजसादिषु न कोऽपि विकारः इति भावः। कमलौ कमलः इत्यादि उक्तं खलु। नाम औजसादयः प्रत्ययाः यदा अत्र परतः भवन्ति तदा यः कोऽपि विकारः नाम परिवर्तनं न भवति शब्दे इति भावः। कमल औ कमलौ। समीचीनं। ततः बहुवचने कमलः जस् इति भवति, कमलः इति रूपं। सम्बोधने हे कमल्, हे कमलौ, हे कमलः पूर्वदेव। द्वितीयाविभक्तेः रूपाणि दत्तवान् व्याख्याता। कमलं कमलौ कमलः।
अमि औटि शशि च त्रीणि रूपाणि इमानि भवन्ति। तृतीयायाः रूपाणि लिखति कमला कमलाभ्यां कमलभिः। एकवचने कमला यथा टा प्रत्ययः भवति, द्विवचने क्षन्तव्यः कमलाभ्याम् इति न कमल्भ्याम्। एवं खलु कमलशब्दात् खलु भ्यां प्रत्ययः भवति, अतः कमल्भ्याम् इति रूपं भवति। बहुवचने कमल्भिः, भिसि सति इदं रूपं भवति। चतुर्थी विभक्तेः एकवचनस्य रूपं दत्तवान् कमले, ङे प्रत्ययः भवति। तदनन्तरं द्विवचने कमल्भ्यां, बहुवचने कमल्भ्यः, षष्ठ्यां कमलः, नैव पञ्चम्याम् एकवचने कमलः, द्विवचने कमल्भ्यां, बहुवचने कमल्भ्यः। षष्ठ्याः एकवचनस्य द्विवचनस्य बहुवचनस्यापि रूपत्रयं तत्र लिखति कमलः कमलोः कमलाम् इति। अग्रे कथयति सुपि विशेषमाह, नाम सुपि परतः विशेषं कथयति। कं विशेषं कथयति? षत्वं कमल्ष्विति मूले रूपं दत्तं खलु कमल्षु, परन्तु सप्तमी विभक्तेः एकवचने किं रूपं तर्हि? कमली। सम्यक्। द्विवचने कमलोः, बहुवचने कमल्षु इति भवति। कथयति लकारस्य इण्त्वात् इति भावः। एवं किल, नाम तत्र आदेशप्रत्यययोः इत्यनेन सूत्रेण अस्य षकारस्य नाम सकारस्य षत्वं भवति। कुतः? यतोहि आदेशप्रत्यययोः इत्यत्र इणकोः इति योऽयम् अधिकारः अनुवर्तते, तस्य तत्र इण् इति यः अधिकारत्वेन आयाति तत्सम्बद्धः वर्णः अथवा तस्मिन् यः वर्णः भवति लवर्णः, सः अत्र वर्तते कमल् इति, ल इति इणभूतः इत्यर्थः। समीचीनम् इति अत्र रूपं सिद्धं भवति। अग्रे कथयति तोयमाचष्टे तोय इति। इदानीं यकारान्तविषये कथयन्नस्ति। हयवरल, यद्यपि यकारान्तस्य पूर्वं चर्चा कर्तव्या आसीत्, परन्तु अधुना आगत्य यकारान्तविषये कथयन् अस्ति। यद्यपि पूर्वं मया किञ्चित् अय, नाम अय इति यथा आदेशः वर्तते तस्य वा रूपाणि भवितुमर्हन्ति इत्येतत् तानि अविकृतानि एव भवन्ति, किञ्च लोके तानि रूपाणि न भवन्ति, शास्त्रे तु कथञ्चित् वक्तुं शक्यन्ते इति पूर्वमुक्तं, परन्तु व्याख्याता अत्र कथयन् अस्ति। यद्यपि प्रत्याहारसूत्रवर्णक्रमे तु यकारः पूर्वं वर्तते, लकारः अनन्तरं वर्तते। अस्माभिः तु वकारान्ताः पठिताः, रेफान्ताः पठिताः, अधुना तत्र लकारान्ताः अपि पठिताः। एवं खलु। इदानीं मध्ये अत्र आगत्य यकारान्तविषये कथयन् अस्ति। यद्यपि मूले अयं विषयः नोक्तः वर्तते, व्याख्याता कथयन् अस्ति किं? तोयमाचष्टे तोय, यथा कमलमाचष्टे कमल् इति साधितं, तद्वत् तोयमाचष्टे तोय इत्यपि भवितुमर्हति। समाना एव प्रक्रिया अत्रापि स्यात्। कथयति इत्यादि यकारान्तास्तु न सन्त्येव, नाम एवं रीत्या यकारान्तशब्दाः तु न भवन्त्येव इति। कुतः? कथयति क्विपि लोपो व्योर्वलिः इति यलोपस्य दुर्वारत्वात्, नाम क्विप् प्रत्ययः अत्र यदि क्रियते चेदपि तोयमाचष्टे इत्यादिषु अर्थेषु, तर्हि प्रकृते अत्र क्विपि परतः यः तोय इत्यस्य यकारः वर्तते तस्य यकारस्य लोपः भवति, लोपो व्योर्वलि। यतः प्रत्ययलक्षणत्वेन क्विप् परतः लभ्यते, स च हलादिः भवति, अतः तत्र लोपः सम्भवति। एवं खलु। अतः यकारान्तः न सम्भवन्ति इति भावः। तर्हि यत्र क्विप् नास्ति, यथा अय इत्यादयः प्रयोगाः वर्तन्ते, तत्र तु रूपाणि भवेयुः एव खलु। अस्तु, अग्रे कथयति णिलोपस्य स्थानिवत्वं तु न भवति, नाम तोयम् आचष्टे तोय इत्यत्र
णिच् क्रियते आदौ, यथा अस्माभिः कमल् इत्यत्र णिच् दृष्टः खलु, तद्वत् अत्रापि णिच् क्रियते, तत् करोति तदा चष्टे इत्यस्मिन् अर्थे। कथयति णिलोपस्य स्थानिवत्वं तु न भवति, कथयति यलोपे तन्निषेधात्। कुतः कुतः यलोपे निषेधः? किं वचनं पठितमस्ति अस्माभिः, स्मरामः किं? न पदान्तद्विर्वचनवरे यलोपस्वरसवर्णानुस्वारदीर्घचश्चरविधिषु, तत्र यलोपविषयः चर्चितः भवति। अतः समीचीनं। कथयति वस्तुतः न पदान्ताः हलो यणः सन्ति इति। नाम पदान्ताः हलः नाम हलन्तः, तत्र यणः नाम यणप्रत्याहारे ये तत्र नाम अस्य भाष्यस्य वचनं भवति किमुक्तं? न पदान्ताः हलो यणः सन्ति, नाम हलः अपि च यणः पदान्ते न लभ्यन्ते इति कथ्यते। इति लणसूत्रभाष्यात् अनभिधानम् एवं जातीयकानाम् इति हरदत्तः। एवं खलु? नाम पदान्ताः हलः अर्थात् व्यञ्जनानि, यणः सन्ति नाम यणप्रत्याहारे ये वर्णाः य वर ल ते पदान्ताः न भवन्ति इति अर्थः स्वीक्रियेत। कथयति इति लणसूत्रभाष्यात् अनभिधानम् एवं जातीयकानां, नाम एवं जातीयकानां शब्दानाम् अनभिधानम् एव वक्तव्यम् इति कदाचित् तोय इत्यादीनां शब्दानां विषये उक्तं स्यात्, परन्तु यणः पदान्ताः न सन्ति इत्यपि नास्ति। तद् कथयन् अस्ति अग्रे। कुतः? भो भगो इति सूत्रे वृक्षौ करोति इति भाष्यं तु एकदेश्युक्तिरिति तदाशयः इत्यलम्। नाम तर्हि कथं भाष्यकारः वृक्षौ करोति इति प्रयुङ्क्ते? तत्र वकारान्तः शब्दः वृक्षौ इति प्रयुक्तः। कथयति इति भाष्यं तु एकदेश्युक्तिः नाम एकदेशिनः उक्तिः कस्यचित् वर्तते, नाम कश्चन पक्षः तत्र उक्तः वर्तते, तस्मिन् पक्षे अयं शब्दः तत्र उक्तः वर्तते। वस्तुतः वकारान्ताः अपि शब्दाः भवन्ति इति वस्तुतः नास्ति, परन्तु तथा कथं प्रतिपाद्यते? यतः पूर्वम् अस्माभिः सुदिव इति शब्दः पठितः एव खलु, सुद्यौः सुदिवौ सुदिवः सुदिवम्। तर्हि सोऽपि शब्दः न स्यात् यदि भाष्यस्य अत्रत्यं विषयं वयं पूर्णतया प्रामाण्येन स्वीकृत्य, नाम यद्यपि प्रामाण्यमेव वर्तते, परन्तु भाष्यस्य एतद्वचनम् आदाय हरदत्तः तत्र यथा प्रतिपादयन् अस्ति, नाम एतादृशानां शब्दानाम् अभिधानमेव न भवति, प्रयोगः एव न भवति इति। तर्हि सुदिव इति वकारान्तशब्दः यतः साधितः तस्य अनुपपत्तिः खलु स्यात्, अत एव हरदत्तः कथयति इत्युक्तं। नाम इदं पूर्णतया अस्माकीनं मतम् इति न, हरदत्ताचार्यः भाष्यस्य एवम् अभिप्रायं प्रकटयति इति भावः। सम्यक्। विस्तरस्तु भाष्ये एव तत्र द्रष्टव्यः यद् भाष्यकारः किं मनुते इति। मनुते इति कृत्वा एव वकारान्तः पूर्वम् अस्माभिः शब्दः साधितः, रेफान्तोऽपि अत्र साधितः वर्तते, सः तु अस्ति एव। अतः पूर्णतया निराकरणमपि यणन्तानां शब्दानाम् अस्माभिः कर्तुं नैव शक्यते। समीचीनम्। अस्तु। इति लान्ताः नाम लकारान्ताः शब्दाः अत्र सिद्धाः भवन्ति। अत्र विशेषः नास्ति, एकः एव शब्दः दृष्टः। एवम् अन्यः कश्चन शब्दः यदि लभ्यते तर्हि तस्य शब्दस्यापि अस्माभिः सिद्धिः अत्र वक्तुं शक्यते। समीचीनम्। अग्रे कथयति व्याख्याता अथ मकारान्ता निरूप्यन्ते इति। अधुना मकारान्ताः सन्ति ये शब्दाः तेषां निरूपणं कुर्मः इति कथयति। अथ प्रपूर्वात् नाम मूले तत्र अस्माभिः
प्रशान् प्रशामौ प्रशामः इत्यादीनि रूपाणि साधनीयानि वर्तन्ते। यस्य प्रशान् शब्दस्य सन्धिप्रकरणे किञ्चित् अस्माभिः निषेधमुखेन परिचयः प्राप्तः आसीत्, नश्चव्यप्रशान् इत्यत्र। सः प्रशान् इति प्रशामौ प्रशामः इत्यादीनि रूपाणि कथं सिद्ध्यन्ति, कथं च अस्य यद्यपि अन्ते निष्पन्नस्य शब्दस्य अन्ते नकारः श्रूयते, परन्तु अस्ति एषः मकारान्तः शब्दः, कथम् एषः मकारान्तः भवति इति अस्मिन् विषये इदानीमत्र अग्रे पठनीयम् अस्ति। कथयति, अथ प्रपूर्वात् शमुधातोः क्विपि, नाम प्र उपसर्गः यदा पूर्वं भवति ततः शमु इति धातुः भवति, तस्मात् धातुः क्विपि परतः अनुनासिकस्य कुज्झलोः क्ङिति, एवं खलु, प्र शं क्विप्, क्विप् अत्र कर्तृर्थे। कथयति अनुनासिकस्य कुज्झलोः क्ङिति दीर्घे, तेन दीर्घः क्रियते, दीर्घे सति नाम शमु इत्यत्र शम् इत्यत्र शमु इति उदितधातुः भवति, तस्य शम् इति अवशिष्यते, प्र शं क्विप्। तर्हि इति दीर्घे सति निष्पन्ने प्रशां शब्दे शम् इत्यत्र यः अकारः वर्तते तस्य दीर्घः एतेन सूत्रेण क्रियते, अनुनासिकस्य कुज्झलो क्ङिति। प्रशाम् इति शब्दः मूलतः सिद्धः भवति, क्विप् प्रत्ययः अत्र कृतः, अतः क्विबन्तत्वात् प्रकृते कृदन्तत्वम् अस्य भवति। कृदन्तत्वं न यतोहि क्विप् कृतप्रत्ययः वर्तते, कृदन्तत्वात् कृतद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञा अपि अस्य भवति, अतः सुबुत्पत्तिः सम्भवति। कथयति प्रशां शब्दे विशेषमाह, नाम विशेषं कथयति, विशेषं यं कथयति तद् अग्रे सूत्रं भवति, सूत्रं च भवति एवं मोनो धातोः इति। तत्र पदपरिचयं कारयन्नस्ति व्याख्याता। मह इति षष्ठ्यन्तं धातोरित्यस्य विशेषणं, नाम सूत्रे मह इति यदुक्तं तत्र षष्ठी इति विभक्तिः वर्तते, तद् सूत्रे एव धातोः इति यत्पदं पठितं वर्तते तस्य विशेषणं भवति। कथयति तदन्तविधिः, अतः तदन्तविधिः भवति, अर्थात् मकारान्तात् मकारान्तस्य धातोः इति, एवं खलु। द्वितीयं पदं भवति नः, तद् प्रथमान्तं भवति, तत्र अकारः उच्चारणार्थकः भवति। ततः धातोः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनं भवति। किम् अत्र अनुवर्तते तद् कथयति, पदस्य इति अधिकृतं, यतोहि षष्ठाध्यायस्य द्वितीयपादस्य चतुष्षष्टितमम् इदं सूत्रं भवति, अतः पदस्य इति अधिकारः अत्र लभ्यते, समीचीनं। ततः कथयति स्कोः संयोगाद्योरन्ते च इत्यतः अन्ते इत्यनुवर्तते। तदाह नाम सूत्रार्थम् आहत्य इत्थं फलितं भवति, मान्तस्य धातोरित्यादिना, मूले पश्यन्तु, मान्तस्य धातोः नः स्यात् पदान्ते। नाम मकारान्तः यः धातुः तस्मात् धातोः नाम तस्य धातोः तस्मात् इति न, तस्य एव धातोः नकारः नाम नत्वं स्यात्, परन्तु सः प्रशाम् इत्यत्र विद्यमानः मकारः यदि पदस्य अन्ते भवति तर्हि एव नान्यथा, एवं खलु। कथयति व्याख्याता अलोन्त्यस्य इति मकारस्य भवति, नाम अलोन्त्यस्य इत्यनेन सूत्रेण अत्र अन्ते यः मकारः अस्ति श्रूयमाणः तस्य मकारस्य स्थाने एव अयं नकारादेशः भवति इति भावः। कथयति तत्र सोर्हल्ङ्यादिलोपे सति, एवं खलु, नाम यः सुप्रत्ययः भवति
सुप्रत्ययः तु भवति प्रशां शब्दात् सुप्रत्ययः भवति, तस्य हल्यादिना लोपः भवति। नकारस्य प्रातिपदिकान्तत्वात् एवं खलु, नकारः प्रातिपदिकस्य अन्ते लभ्यते, मोनोधातुः इत्यनेन कृतः खलु नकारादेशः, म इत्यस्य स्थाने न इति, प्रशान् इति लभ्यते, तस्य विषये उच्यमानं वर्तते। नकारस्य प्रातिपदिकान्तत्वात् पदान्तत्वात् च, प्रातिपदिकस्य अन्ते अपि वर्तते, पदस्य अन्ते अपि वर्तते। नलोपः प्रातिपदिकान्तस्य इति नलोपम् आशङ्क्य आह, नाम अत्र नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः एव स्यात् वानः। अतः इति शङ्कां पुरस्कृत्य कथयति। किं कथयति? नत्वस्येति, मूले पश्यन्तु, नत्वस्य असिद्धत्वान्नलोपो न, नाम त्रिपाद्यां नलोपः प्रातिपदिकान्तस्य इति सूत्रं मोनोधातोः इति सूत्रात् पूर्वत्वं भजते। अतः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं भवति इति खलु उच्यते। अतः नलोपः प्रातिपदिकान्तस्य दृष्टौ मोनोधातोः इति सूत्रमेव नास्ति, तर्हि मोनोधातोः इति सूत्रेण विहितं नत्वमपि नास्ति, नकारः एव नास्ति, तर्हि नलोपः प्रातिपदिकान्तस्य इति तत्र नकारं न पश्यत्येव, सः तु मकारमेव जानाति। मकारस्य च लोपः तेन न क्रियते, तत्र सम्बन्धः एव नास्ति, अतः नकारः अत्र न लुप्यते। प्रशान् इत्येव प्रथमाविभक्तेः एकवचने भवति। तदेव अग्रे उक्तवान्, प्रशान्ति, प्रशाम्यति इति प्रशान्, नाम प्रशमनं यः करोति सः प्रशान् भवति। तदेव प्र उपसर्गपूर्वकं धातोः क्विपि प्रशाम्यति इति प्रशान् इति अर्थः लभ्यते इति भावः। कथयति, स्वरादिपाठे अपि अस्य नाव्ययत्वं, नाम स्वरादिपाठे स्वरादिगणे प्रशान् शब्दः पठ्यते, तथापि अस्य अव्ययत्वं न भवति। स्वरादिगणे पठितानां शब्दानाम् अव्ययत्वं भवति, केन? स्वरादिनिपातमव्ययम् इत्यनेन। तथापि अत्र अस्य अव्ययत्वं नास्ति। कुतः? सत्त्ववाचित्वात्, अद्रव्यार्थाः एव तत्र विद्यमानाः अव्ययत्वं भजन्ते। ये तु द्रव्यार्थाः वर्तन्ते, सत्त्वं नाम द्रव्यार्थत्वं, तच्च अस्माभिः चादयो सत्त्वे इत्यत्र पठितं, सत्त्वं किम् असत्त्वं किं, समीचीनं। सत्त्ववाचित्वम् अस्य वर्तते, अतः कृत्वा अत्र प्रशान् शब्दस्य स्वरादिगणे पाठे सत्यपि अव्ययत्वं न भवति। तर्हि किं प्रयोजनं तत्र अस्य पाठस्य? कथयति, प्रयोजनमस्ति, यतोहि सत्त्ववाचकत्वमेव अस्य वर्तते इति नास्ति, असत्त्वपक्षोऽपि अस्य वर्तते। कथयति, असत्त्ववाचित्वे तु स्वरादिपाठात् अव्ययत्वम् एव इति भावः। द्रव्यगुणक्रियाभिः संयुक्तत्वं, द्रव्यत्वं गुणत्वं क्रियात्वं वा यदि तस्य शब्दस्य भवति तर्हि तत्र सत्त्वं वर्तते, तद् नास्ति यदि तर्हि असत्त्वत्वं भवति इति अस्माभिः चादयो सत्त्वे इत्यत्र व्याख्याने पठितं। प्रशां शब्दस्य विषये उभयथापि व्यवहारः अस्ति। इदं सत्त्ववाचकत्वेनापि व्यवह्रियते, प्रयुज्यते, असत्त्ववाचकत्वेनापि प्रयुज्यते। कथयति, प्रशान्भ्यामिति, नाम अग्रिमाणि रूपाणि एषः कथयन्नस्ति, परन्तु मूले तु ततः पूर्वं पश्यन्तु, प्रशान्, प्रशामौ, प्रशामः, यत्र यत्र अजादिविभक्तिः परतः वर्तते तत्र तत्र पदत्वं प्रशां शब्दस्य न लभ्यते। पदत्वं न लभ्यते तर्हि पदस्य अन्ते सः मकारः भवति इति नाङ्गीकर्तुं शक्यते, तस्य मकारस्य नत्वं चापि न भवति। एवं किल? अतः प्रकृते मकारः तथैव तिष्ठति, औ विभक्तिः यदा परतः भवति अथवा या कापि अजादिः विभक्तिः परतः भवति। अतः प्रशामौ, प्रशामः, द्विवचने प्रशामौ, बहुवचने प्रशामः इति रूपं भवति।
द्वितीया विभक्तेः एकवचने प्रशामम् एवं खलु, द्विवचने प्रशामौ, बहुवचने प्रशामः। तृतीया विभक्तेः एकवचने प्रशामा। द्विवचने प्रशान्भ्यां, तत्र भ्यामि परतः स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं लभ्यते। तस्य च पदत्वस्य बाधं कर्तुं निमित्तं किमपि नास्ति, अर्थात् भसंज्ञायाः अत्र अवकाशः नास्ति इत्यर्थः। समीचीनम्। अतः प्रशान्भ्याम् इति नकारस्य तत्र श्रवणं भवत्येव। व्याख्याता कथयति भ्यामादौ हलि स्वादिषु सर्वनामस्थाने इति पदत्वान्नत्वमिति भावः। सम्यक्। इत्यादीति मूले उक्तं खलु, इत्यादि नाम इत्यादीनि रूपाणि अत्र ज्ञेयानि। भिसि परतः प्रशान्भिः इति रूपम्। चतुर्थी विभक्तेः एकवचनस्य रूपं दत्तवान् प्रशामे, द्विवचनस्य प्रशान्भ्यः, बहुवचने नैव, द्विवचने तु किं रूपं प्रशान्भ्यां, बहुवचने प्रशान्भ्यः। ततः पञ्चमी विभक्तेः एकवचनस्य रूपं दत्तं वर्तते प्रशामः, द्विवचने प्रशान्भ्यां, बहुवचने प्रशान्भ्यः पूर्ववत्। षष्ठी विभक्तेः एकवचनस्यापि रूपं दत्तवान् अस्ति प्रशामः। ओसि परतः प्रशामोः, यतः भत्वात् भत्वेन पदसंज्ञा बाध्यते। प्रशामां षष्ठी विभक्तेः बहुवचनस्य रूपं भवति प्रशाम् आम्, प्रशामाम्। सप्तमी विभक्तेः एकवचने प्रशामि इति रूपं भवति। सम्यक्। द्विवचने प्रशामोः पूर्ववत्। बहुवचने रूपद्वयं भवति। कथयति प्रशान्त्सु प्रशान्त्सु। कुतः प्रशान्त्सु इति चेत् कथयति नश्च इति धुड् विकल्पः, सन्त्सः इति प्रयोगः अस्माभिः साधितः आसीत्, भवन्तः स्मरेयुः तत्र नश्च इति सूत्रपठनवेलायां। सम्यक्। अतः धुटः विकल्पः अत्र भवति। समीचीनम्। अग्रे कथयति अस्तु, तर्हि प्रशान् शब्दस्य रूपाणि अत्र सम्पन्नानि। सम्बोधनं न उक्तं, सम्बोधनमपि प्रथमावदेव समानं। हे प्रशां, हे प्रशामौ, हे प्रशान्, हे प्रशामौ, हे प्रशामः, एवं रीत्या। सम्यक्। अयं कश्चन अत्र विशेषः उक्तः। इदानीं मकारान्तेषु एव अग्रे इतोपि अस्ति चर्चा, चिन्तनं। किं शब्दः यः वर्तते सर्वादिगणे पठितः मकारान्तः, तस्य विषये विशेषाः अग्रे इदानीम् उच्यमानाः वर्तन्ते। कथयति अथ कायतेर्डिभिः इति निष्पन्नः किं शब्दः। डिभिः इति न डिमिः इति, तत्र लेखनं नाम पुस्तकस्य प्रिण्ट् तथा स्यात्। भिः इति दृश्यते, वस्तु भिः नास्ति, डिमि मि इति अस्ति। किं कथयति कायतेर्डिमिः इति निष्पन्नः किं शब्दः, अर्थात् कायतेः इति स्तिपानिर्देशः वर्तते कै शब्दे इति धातोः। कः धातुः अत्र मूलतः कै इति, तस्मात् औणादिकः प्रत्ययः अत्र क्रियते डिमि प्रत्ययः। कः प्रत्ययः डिमि। एषः अस्य अत्र इकारः यः वर्तते सः उच्चारणार्थकः, डकारः यः वर्तते तस्य इत्संज्ञया लोपः भवति। किमवशिष्यते प्रत्ययस्य इम्। धातुः कः कै, आहत्य का स्थितिः लब्धा कै इम्। समीचीनम्। इदानीं टेः इत्यनेन प्रकृते अथवा डित्तुसामर्थ्यात् अभस्यापि टेर्लोपः इत्यनेन सूत्रेण कै इति अस्य धातोः टिभागः यः वर्तते ऐ इति तस्य लोपः भवति। क इं किम् इति शब्दः सिद्धः भवति।
तदेव कथयन्नस्ति कायतेर्डिमिरिति निष्पन्नः किं शब्दः प्रष्टव्ये वर्तते, नाम प्रष्टव्यार्थे वर्तते, प्रश्नार्थे वर्तते इति भावः। तस्य विशेषणाः, नाम तस्मिन् शब्दे तत्र कश्चन विशेषः भवति, अतः तं विशेषम् अधुना कथयति। किं कथयति? किमः कः इति सूत्रम्। सप्तमाध्यायस्य द्वितीयपादस्य तत्र त्र्युत्तरशततमं सूत्रं वर्तते। किमः इति प्रथमं पदं षष्ठ्यन्तं भवति, किम् इति मकारान्तस्य, कः इति प्रथमान्तं भवति विधीयमानम् अत्र। समीचीनं। विधीयमानं यद् वर्तते तत् अकारान्तं भवति, क इति कः। व्याख्याता कथयति विभक्ताविति, मूले उक्तं खलु किमः कः स्यात् विभक्तौ, नाम किम् इत्यस्य स्थाने क इति आदेशः भवति यदा विभक्तिः परतः भवति तदा। कथयति अष्टन आविभक्तौ इत्यतस्तदनुवृत्तेरिति भावः। नाम विभक्तौ इति कुतः अनुवृत्तः इति चेत्, नाम विभक्तौ इति पदं कुतः अनुवृत्तम् इति चेत् अष्टन आविभक्तौ इत्यतः अनुवृत्तम् इति भावः। समीचीनम्। अग्रे कथयति अग्रिमा प्रक्रिया यद्यपि अत्र वक्तव्या वर्तते, कः कौ के इत्यादयः आदेशाः अत्र इत्यादीनि रूपाणि अत्र साधनीयानि वर्तन्ते, परन्तु इतः पूर्वं सैद्धान्तिकी काचित् चर्चा वर्तते क्रियमाणा। यद्यपि इतः परं किमपि नावशिष्टं, सुप्रत्ययः परतः वर्तते, किम् इति शब्दस्य स्थाने क इति आदेशः कृतः, यथा रामः रामौ रामः इति शब्दाः सिद्ध्यन्ति तद्वत्, अथवा सर्वशब्दः यथा सिद्ध्यति तद्वत् कः कौ के इति इत्यादीनि रूपाणि अग्रे अस्माभिः साधयिष्यन्ते, तत्र विशेषः नास्ति, रूपसिद्धिरेव विशेषः वर्तते। परन्तु ततः पूर्वं केचन सिद्धान्ताः अत्र वर्तन्ते, ये सिद्धान्ताः अस्माभिः नूनमेव भवन्ति अत्र श्रोतव्याः, आत्मसात् कर्तव्याः। समीचीनं। तदेव कथयति ननु इमः इत्येव सूच्यताम् वा न वा? किमः कः इति कुतः अपेक्षितम्? इमः इत्येव सूच्यताम्। कथयति त्यदादिनामः इत्यनुवृत्तौ त्यदादिनाम् इमः अकारः स्यात् इति अर्थलाभात्। सूत्रम् एकमेव करोतु इति कथयन् अस्ति। किं तद्? इमः षष्ठ्यन्तं, तत् षष्ठीविभक्तेः एकवचनान्तम्, अर्थात् इम् इत्यस्य स्थाने सः इम् क्व अस्ति? सः इम् किम् इत्यत्र अस्ति। समीचीनं। कथयति इमः इत्येव सूत्रितां त्यदादिनामः इत्यनुवृत्तौ, नाम त्यदादिनामः इत्यस्य तत्र अनुवर्तनं भवति। तर्हि अर्थः कः लभ्यते? अर्थः एवं लप्स्यते। कथं? त्यदादीनां, नाम त्यदादयः ये वर्तन्ते शब्दाः, अथवा त्यदादीनि यानि शब्दस्वरूपाणि वर्तन्ते, तेषाम् इमः अकारः स्यात्, नाम तेषां यः इम् इति वर्तते तस्य अकारः भवेत्। अतः किम् इत्यत्र यः इम् इति एतावान् भागः वर्तते तस्य स्थाने अ इति आदेशः जातः यदि, तर्हि क अ क सिद्धं खलु, लाघवमपि अस्ति खलु। किमः कः इति सूत्ररचने तु गौरवमस्ति, मात्रागौरवं भवति। इमः इत्येव कथयतु। कः कौके इत्यादीनि रूपाणि सेत्स्यन्ति, का आपत्तिः, का तत्र समस्या इति चेत् समस्याः सन्ति। ताः समस्याः काः वर्तन्ते इत्येतस्मिन् विषये वयम् अग्रिमे पाठे पठिष्यामः। समीचीनम्। अद्यतनपाठे तावत्
एतावानेव विशेषः किमः कः इत्यत्र यः उत्थापितः पूर्वपक्षः तमेव वयम् अद्यतनपाठे पठन्तः स्मः, तमेव च बुद्धौ स्थापयिष्यामः। तं पक्षं स्मरन्तः अग्रिमं विषयं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्त पुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 10मः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।